श्रीगणपतिस्तोत्रम्। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि। ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि। परतन्त्रत्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि। सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि। परतन्त्रत्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि। सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलम्। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठज्येष्ठाय ते नमः। स्मरणाद्यस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्य सिद्धिं जन्तुर्गमिष्यति। स त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजिता। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्मा पते ब्रह्म समीडिता। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला न पस्पर्शयतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्र त्वमीशते। स त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्ष विद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवर्भकोक्तिवत्। सत्कवीनां मध्य एव नैकाण्वंशकविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामदा। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्न त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मेते ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नीशः प्रसीद कृपयोद्धरा। प्रणामं कुर्वेतोऽनेन सदानन्द प्रसीद मे। श्रीवासुदेवानन्द सरस्वती विरचितं समन्त्रकं श्रीगणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गं गणपतये नमः।